नमस्कारम्। एते मम संस्कृतेन यात्रायाः विषया अस्ति। प्रथमभाग किमर्थमहं संस्कृतं पठितवती। अनेकानि कारणानि सन्ति। अस्माकं ग्रन्थं पठितुं शक्नुतवान्, अस्माकं संस्कृति इतिहासः इत्यादिभः सर्व अवगच्छतुं शक्नुवन्। परन्तु एकम् एव कारणम् अस्ति। मम आर्यपुत्र मम मातृभाषा भिन्न भिन्न आसीत्। तदा अन्ते वयम् आङ्ग्लभाषे वार्तालापं कर्तुम् आरम्भितवान्। यदा वयं बालस्य योजनां कृतवन्तः तदा वयं न इष्टितवन्तः ते आङ्ग्लभाषा मातृभाषा भवतु। सः अन्ते तत् पठिष्यति। तदा संस्कृतम् आगतम्। यदा संस्कृतमस्ति तदा संस्कृति अस्ति। किं चिन्तयतु? तदनन्तरम् अहं वदिष्यामि कथम् अहं संस्कृतं पठितवती। प्रणाम।